क्षमस्व भगवन्त्यं भक्षमासीले परात्परे शुद्धः सत्यस्वरूपे च कोपादिपरिवर्जिते उपमे साध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वरद्यदि देवि त्वां त्वत्कला सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मी स्वं मत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मीर्गुहे गुहे इत्युक्त्वा देवता सर्वा मुनयो मनवस्तदा रूरुदुर्नम्रवदना शुष्कः कण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् पातरुद्धाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् भ्रष्टराज्यो लभेद् राज्यं भ्रष्टः श्रीलरभ्रेति श्रियम् हतबन्धुर्लभेद् बुन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनम् हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्पदम् इति श्री सर्वदेवकृतलक्ष्मी स्तोत्रम्। क्षमस्व भगवन्त्यं भक्षमासीले परात्परे शुद्धः सत्यस्वरूपे च कोपादिपरिवर्जिते उपमे साध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलं सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वरद्यदि देवि त्वां त्वत्कला सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मी स्वं मत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वं च बृन्दावने वने कृष्णप्रिया त्वं बाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मीर्गुहे गुहे इत्युक्त्वा देवता सर्वा मुनयो मनवस्तदा रूरुदुर्नम्रवदना शुष्कः कण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् पातरुद्धाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं
సుశీలాం సుందరీం రమ్యామతి సుప్రియవాదినీం పుత్రపౌత్రవతీం శుద్ధాం కులజాం కోమలాం వరాం అపుత్రో లభతే పుత్రం వైష్ణవం చిరజీవినం పరమైశ్వర్యయుక్తం చ విద్యావంతం యశస్వినం భ్రష్టరాజ్యో లభేద్రాజ్యం భ్రష్టః శ్రీలరభ్రేతి శ్రియం హతబంధుర్లభేద్ బుందుం ధనభ్రష్టో ధనం లభేత్ కీర్తిహీనో లభేత్ కీర్తిం ప్రతిష్ఠాం చ లభేద్ ధ్రువం సర్వమంగళదం స్తోత్రం శోకసంతాపనాశనం హర్షానందకరం శాశ్వద్ధర్మమోక్ష సుహృత్పదం ఇది శ్రీ సర్వదేవకృత లక్ష్మీ స్తోత్రం.